श्रीशनिरक्ष्यास्तोत्रम्। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोग ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हृदि श्रीशनैश्चर देवतायै नमः। सर्वांगे श्रीशनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोग ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हृदि श्रीशनैश्चर देवतायै नमः। सर्वांगे श्रीशनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोग ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हृदि श्रीशनैश्चर देवतायै नमः। सर्वांगे श्रीशनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु। कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति। घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु। स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु। सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु। ग्रहराजः कटिं पातु सर्वतो रविनन्दनः। पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः। रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां। सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे पाठे विनियोग ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः। मुखे गायत्री छन्दसे नमः। हृदि श्रीशनैश्चर देवतायै नमः। सर्वांगे श्रीशनैश्चर प्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु।
कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः।
ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति
घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः
श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्रे छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्रे छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्रे छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु ग्रहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्रे छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु
सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः। ॐ अस्य श्रीशनिस्तवराजस्य सिन्धुद्वीपऋषिः गायत्री छन्दः श्रीशनैश्चरदेवता श्रीशनैश्चरप्रीत्यर्थे पाठे विनियोगः ऋष्यादिन्यासः। शिरसि सिन्धुद्वीपर्षये नमः मुखे गायत्री छन्दसे नमः हृदि श्रीशनैश्चरदेवतायै नमः सर्वाङ्गे श्रीशनैश्चरप्रीत्यर्थे विनियोगाय नमः। शिरो मे भास्करिः पातु भालं छायासुतोऽवतु कोटराक्षो दृशौ पातु शिखिकण्ठनिभः श्रुति घ्राणं मे भीषणः पातु मुखं बलिमुखोऽवतु स्कन्धौ संवर्तकः पातु भुजो मे भयदोऽवतु सौरिर्मे हृदयं पातु नाभिं शनैश्चरोऽवतु गृहराजः कटिं पातु सर्वतो रविनन्दनः पादौ मन्दगतिः पातु कृष्णः पात्वखिलं वपुः रक्ष्यामेतां पठे नित्यं सौरेर्नाम बलैर्युतां सुखे पुत्रे चिरायुश्च स भवेन्नात्र संशयः।